स्वागतम् अस्मिन् तृतीयसत्रे। गतसत्रद्वये अस्माभिः अधीतं यत् मातृकाशास्त्रं नाम किम्, पुनश्च लिपिशास्त्रस्य इतिहासः कः इति। अद्य तावत् विवेच्यः विषयः ग्रन्थसम्पादनं कथं विधेयम् इति। ग्रन्थसम्पादनम् आधारीकृत्य इदं सत्रं प्रवृत्तं भवति। तत्रादौ अहं मम प्रस्तुतिं दर्शयितुम् इच्छामि। भवद्भिः सर्वैरपि प्रस्तुतिं द्रष्टुं शक्यते इति प्रस्तुति द्रष्टुं शक्यते इति चिन्तयामि। Aspects of manuscript editing and textual criticism इति आङ्ग्लभाषया। मातृका सम्पादनं कथं, ग्रन्थसम्पादनं नाम किम् इत्यस्मिन् विषये अद्यतनं सत्रम्। टेक्स्चुअल क्रिटिसिजम नाम ग्रन्थसम्पादनम् इति मया उक्तम्। ग्रन्थानां नाशप्राप्तिः कथं सम्भवति इति अनेन श्लोकेन अस्माभिः ज्ञातुं शक्यते। महाभारततात्पर्यनिर्णये अयं श्लोकः विद्यते। क्वचित् ग्रन्थान् प्रक्षिपन्ति क्वचित् अन्तरितानि च कुर्युः क्वचिच्च व्यत्यासं प्रमादात् क्वचित् अन्यथा। टेक्स्चुअल क्रिटिसिजम नाम साइंस ऑफ एडिटिंग। तर्हि कथं सम्पादनं करणीयं कस्यचित् ग्रन्थस्य तस्य विज्ञानम्। तर्हि क्रिटिकली एडिटिंग नाम किम्? तत्र ये पाठाः सन्ति, तत्र ये रीडिंग्स् सन्ति, तत्र पौनःपुन्येन तेषाम् अवलोकनं कृत्वा तेषां पाठभेदानां लेखनपूर्वकं यत् कार्यं क्रियते तद्वारा पूर्वं यद् ओरिजिनल कार्यम् आसीत्, ओरिजिनल नाम मूलरचना आसीत्, मूलरचनायाः समीपं गमनं तदेव क्रिटिकल एडिटिंग इति उच्यते। वस्तुतः क्रिटिकल एडिटर यः भवति तस्य सौभाग्यं पश्यतु। सौभाग्यं नाम स एव ग्रन्थस्य प्रथम संपादकः भवति। एकवारं ग्रन्थस्य अप्रकाशितस्य ग्रन्थस्य सम्पादनं केनचित् कृतं चेत् तस्य नाम सर्वदा लिखितं भवति यद् अस्य ग्रन्थस्य सम्पादकः भवति अमुकजनः। यथा भासस्य नाटकचक्रस्य विषये भवन्तः जानन्ति एव। सर्वत्र विविध ग्रन्थेषु भासस्य विविध नाटकानां नामानि उल्लेखानि प्राप्यन्ते स्म अस्माभिः, परन्तु तानि नाटकानि अप्रकाशितानि आसन्। यदा तत्र त्रिवेण्ड्रम मध्ये टी गणपति शास्त्रिणा 19 नाम विंशशताब्द्याम् एव एतेषां ग्रन्थानां सम्पादनं कृतं। तदुत्तरम् एव भासस्य नाटकानि स्फुटितानि नाम लोकाय अर्पितानि। ततः पूर्वम् उल्लेखमात्रमेव सर्वत्र सर्व ग्रन्थेषु वयं द्रष्टुं पारयामः। तस्मात् तत् कर्म द्वारा टी गणपति शास्त्री महोदय तेषाम् अन्यत्र योगदानानि अपि सन्ति, परन्तु यतोहि इदं कार्यं प्रवृत्तं तेन इति कृत्वा इतिहासे तेषां नाम सुवर्ण अक्षरैः लिखितम्। तर्हि अस्माभिः ज्ञातं टेक्स्चुअल क्रिटिसिजम नाम ग्रंथ संपादनं नाम ग्रंथस्य पाठभेदानां उल्लेखपूर्वकं प्रत्येक पंक्तिशः पठनम् अनन्तरं मूलग्रन्थस्य मूलग्रन्थकर्त्रा यथा उल्लेखः कृतः ग्रन्थः रचितः तस्य समीपं गमनम्। तर्हि एतत् कार्यं शोधकार्यत्वेन शोधकर्तृभिः कर्तुं शक्यम्। समग्र संस्कृतज्ञाः केवलं न, अपि तु ये छात्राः स्वशास्त्र अनुगुणं नाम इदानीं कश्चन आयुर्वेदं पठति, तर्हि आयुर्वेदे पूर्वशः सहस्रशः ग्रन्थाः अप्रकाशिताः सन्ति। तेषां ग्रन्थानां सम्पादनं विधेयं। तत् कार्यं यदि क्रियेत निश्चयेन तस्य फलश्रुतिः लभ्यते।
अपूर्वं जायते तस्मात् न केवलम् अपूर्वं तत्र प्रसिद्धिरपि यशः प्राप्तिरपि भविष्यति तत्र नास्ति संशयः। तर्हि टेक्स्चुअल क्रिटिसिज्म निमित्तं नाम ग्रंथ संपादनार्थं किं किम् अपेक्षितं तत्र लक्षणानि कानि। इदानीं कश्चन सम्पादकः अस्ति तेन किं किं ज्ञातव्यम् अस्ति तस्मिन् विषये किञ्चित् जानीमः। तर्हि षड् वैशिष्ट्यानि कानि इति एकवारम् अहम् उक्तवान्। भाषा विषय ज्ञानं, भाषा वैशिष्ट्यानि यानि सन्ति तस्मिन् विषये ज्ञानं, लिपि विषयकं ज्ञानं, निघण्टु कोश विषयकं ज्ञानं, प्रविधि विषयकं ज्ञानं, तत् शास्त्र इतिहास साहित्य विषयकं ज्ञानम्। इत्थं ज्ञानं सम्पादनीयम्। तदा एव कश्चन सम्पादकः ग्रन्थं सम्पादयितुम् अर्हति। पुष्पिका भागः नाम कः? पुष्पसदृश भागः इति ज्ञायते। पुष्पिका इति नाम कोलोफोन् इति। अहं पूर्वम् उक्तवान् आसम् ग्रन्थस्य अन्ते विद्यमानः भागः अयं। वस्तुतः ग्रन्थस्य अन्तिमं पुटं यत्र ग्रन्थस्य परिसमाप्तिर्भवति, लेखकनिवेदनं भवति, ग्रन्थरचनायाः कालः उल्लिखितः भवति, अन्यानि तत्र अन्ये च विषयाः तत्र उल्लिखिताः भवन्ति। तादृश विषयाः के भवन्ति? टाइटल ऑफ द वर्क नाम यस्य ग्रन्थस्य लेखनं जायते तस्य ग्रन्थस्य शीर्षकं लेखनं लिखितं भवति। अनन्तरं ग्रन्थकर्तुः नाम लिखितं भवति। अनन्तरं ग्रन्थकर्तुः पितरौ यौ स्तः तयोर्नाम लिखितं भवति। अनन्तरं ग्रन्थकर्तुः क्वचित् गुरोः नाम अपि लिखितं भवति। तर्हि अत्यन्तं प्रमुखं भवति ग्रन्थस्य ज्ञानार्थम् इदं पुटं यत्र संपूर्णं तथ्यम् अस्माभिः प्राप्तुं शक्यते। एकम् उदाहरणम् अहं ददामि। इदं वस्तुतः भवति पत्रं यद् मया शोधितं, मया सम्पादितं। तत्र भवन्तः द्रष्टुं पारयन्ति के विषयाः सन्ति। इदं भवति अन्तिमं पुटं श्रीचन्द्रचूड विरचिते। तर्हि ग्रन्थकर्तुः नाम इति श्रीचन्द्रचूड विरचिते कार्तवीर्योदये काव्ये 14 सर्गः। तर्हि ग्रन्थकर्तुः नाम अस्माभिः प्राप्तम्। अनन्तरं टाइम ऑफ द मैन्युस्क्रिप्ट संवत् 1763 वर्षे शके। संवत् किं भवति? 1763। शक संवत्सर किं भवति? 1628 प्रवर्तमाने। तर्हि वयं ज्ञातुं शक्नुमः कस्मिन् समये अनेन लेखकेन अस्य ग्रन्थस्य लेखनं विहितं। परन्तु ग्रन्थकर्तुः कालः वा एषः? नैव, कदाचित् भवितुम् अर्हति। परन्तु प्रायशः अत्र यः कालः उल्लेखितः भवति सः कालः भवति लेखकेन यदा ग्रन्थस्य लेखनं विहितम्। अनन्तरं लेखकनिवेदनं विद्यते। भग्नपृष्ठकटिग्रीवः स्तब्धदृष्टिरधोमुखः कष्टेन लिखितं शास्त्रं यत्नेन परिपाल्यताम्। तर्हि लेखकः किं निवेदयति? भग्नपृष्ठकटिग्रीवः। अस्य ग्रन्थस्य लेखनावसरे मम पृष्ठस्य भञ्जनं जातं, कटेः भञ्जनं जातं, पुनः ग्रीववेदना आरब्धा। तर्हि भग्नपृष्ठकटिग्रीवः। स्तब्धदृष्टि, मम दृष्टिः स्तब्धा जाता। तत्र तुल्यदृष्टि इत्यपि पाठान्तरम्। स्तब्धदृष्टिर् अधोमुखः। अधोमुखं कृत्वा अहं ग्रन्थं बहु कष्टेन लिखितवान्। कष्टेन लिखितं शास्त्रम् इदं यत् शास्त्रमस्ति बहु कष्टेन लिखितमस्ति। अस्य शास्त्रस्य
परिपालनं भवन्तः यत्नेन कुर्वन्तु इति लेखकनिवेदनम्। अनन्तरं डिटेल्स् आफ् द स्क्राइब् नाम लेखकस्य नाम अपि अत्र द्रष्टुं शक्यते। अन्तिमभागे लिखितमस्ति, हरितवर्णेन द्रष्टुं शक्यते, भट्ट लक्ष्मीधरात्मज। इदानीं भट्टलक्ष्मीधरात्मज इति इत्यनेन भट्टलक्ष्मीधर भवति तस्य लेखकस्य पितुः नाम। भट्टलक्ष्मीधरात्मज नारायणेन लिखितोऽयं ग्रन्थः समाप्तिं प्रापत्। तर्हि लेखकस्य नाम नारायणः, तस्य च पितुर्नाम भट्टलक्ष्मीधर इति। तर्हि वयम् एतद् आधारेण बहूनि तथ्यानि ज्ञातुं शक्तवन्तः। एतत् सर्वं पुष्पिकाभागस्य पठनात् सम्भूतम्। तस्मात् प्रथमपुटम् अन्तिमं च पुटं सर्वदा डिस्क्रिप्टिव् कैटलॉग मध्ये दत्तं भवति, यतोहि अस्य ग्रन्थस्य प्रकृतिं ज्ञातुं वयं शक्नुमः किञ्चित् प्रमाणेन। पुनश्च ओमिशन एडिशन लुप्तपाठाः प्रक्षिप्तपाठाः कथं भवन्ति तस्य उदाहरणानि। इदानीं प्रथमं यद् उदाहरणं दत्तमस्ति चित्रकनागरम् इति। तर्हि चित्रकनागरं मध्ये ची अनन्तरम् उपरि द्रष्टुं शक्यते ककारस्य उपरि दण्डत्रयं दत्तमस्ति। तस्य अर्थः कः? सः वर्णः लुप्तः इति, लुप्तपाठः। तर्हि वयम् ओमिशन् इति कथयामः खलु। वस्तुतः अस्य दण्डस्य अर्थः भवति अयं वर्णः न विद्यते। तर्हि च अनन्तरं त्र इत्यस्यैव पठनं भवेत्। अनन्तरं किमस्ति? अतः दुर्गुणाः दुर्लभाः। पश्यतु, साक्षात् विरुद्ध लेखनं। दुर्गुणाः दुर्लभाः, अतः गुणाः दुर्लभाः इति भवेत् पाठः। लेखकेन किं कृतं? दकारस्य उपरि दण्डद्वयं दत्तं। तस्य अर्थः अयं वर्णः न विद्यते। तर्हि इत्थं लेखनस्य या शैली अस्ति, शैल्याः नाम भवति काकपाद। तर्हि एते भवन्ति काकपादाः। यथा काकस्य पादाः भवन्ति तथैव एते दण्डाः दृश्यन्ते। उपरि चित्रकनागरम् इति यत्र लिखितमस्ति तत्र द्रष्टुं शक्यते, साक्षात् काकस्य पाद एव दृश्यते। तस्मात् लेखकाः कुत्रापि ओमिशन् नाम इति परिज्ञातुं यदा इच्छन्ति तदा एवं काकपादस्य उपयोगं ते कुर्वन्ति स्म। तर्हि अतः गुणाः दुर्लभाः इति साधुपाठः। काकपाद नाम अत्र एडिशन् अस्ति। अन्तिमं यदस्ति तत्र स्पष्टं द्रष्टुं शक्यते कथं भूतौ, तत्र भकारः एवं पूर्वं लिख्यते स्म, कथं भूतौ अनन्तरं लोअर देन ग्रेटर देन तथा किमपि अस्ति। अत्र एडिशन अस्ति, कथं भूतौ राम लक्ष्मणौ अनन्तरं निदेश। तर्हि अत्र यद् कथं भूतौ अनन्तरं यत् चिह्नं दत्तम् अस्ति तस्य अर्थः मार्जिन एरिया मध्ये यद् विद्यते, यद् अक्षरं विद्यते तस्य अत्र आनयनम्, अत्र योगः। तर्हि रीडिंग कथं भवति? कथं भूतौ राम लक्ष्मणौ, कथं भूतौ तौ राम लक्ष्मणौ। इत्थम् अस्य सत्रस्य समापनं कुर्मः। अनेन श्लोकेन महाभाष्ये लिखितमस्ति, अनन्तशास्त्रं बहुवेदितव्यं स्वल्पश्च कालः बहवश्च विघ्नाः यत्सारभूतं तदुपासितव्यं हंसो यथा क्षीराम्बु मध्यात्। तर्हि शास्त्रम् अनन्तम् अस्ति, बहु वेदितव्यं, बहु अध्येतव्यं। स्वल्पश्च कालः अत्यल्पः विद्यते। तस्मिन् काले अपि बहवः विघ्नाः समुद्भवन्ति। तस्मात् अस्माभिः किं कर्तव्यं?
यत् सारभूतम् अस्ति तस्य एव उपासना कर्तव्या।